कर्णिका वक्रतुण्डमहाकाय सूर्यकोटि समप्रभा। निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। श्रीमन्महागणाधिपते नमः। बोलिए गणेश जी महाराज की जय। सरस्वती माता की जय। बाबू, इसको रिंग फिंगर में पहन लो, जैसे कल पहने थे। लम गोमेद लहसनिया आ ई जे छै से ऑलराउंडर जेना होइए ने, तेना कोनो चीजमे पहिर कऽ लक्ष्मी माताके सबसँ बेसी पसन्द। एकर रंगो जे छै से भगवान विष्णुके सबसँ प्रिय होइ छनि। जाहि कारण अहाँ कुर्ता पहिरने छी बौआ, हमसब धोती पहिरने छी, ई भगवानके सबसँ फेवरेट कलर छै। आ नारायण संसारके सबसँ पैघ मालिक छथिन, वएह दै छथिन। चाणक्य नीति बिना पुस्तक धारिण्यै नमः। बौआ, तीनूटा वाला अछि ने प्रशांत? ओ जे तीनूटा वाला भगवतीके स्तुति छनि जे वैष्णो देवीमे कहै छनि, सब दिन छै लिखल कि लेब तऽ लऽ लिअ। बौआके हाथमे पुस्तक लेने। नमस्ते शरण्ये शिवे सारकर्त्रे, नमस्ते जगत्तारणे ताहि दुर्गे, अरण्ये रणे दारुणे शत्रु मध्ये, जले संकटे राजगेहे प्रभाते, त्वमेका गतिर्देवी निस्तारहेतुर्नमस्ते जगत्तारिणी ताहि दुर्गे। नमश्चण्डिके चण्डोर्दण्डलीला समुदखण्डिता खण्डला शेषशत्रु त्वमेका गतिर्विघ्न सन्दोहर्त्रे नमस्ते जगत्तारिणे त्राहि दुर्गे। त्वमेका सदाराधिता सत्यवादी ज्ञानेकाखिला क्रोधना क्रोधनिष्ठा इदा पिङ्गला त्वं सुष्माचलाहि नमस्ते जगत्तारिणि त्राहि दुर्गे। नमो देवी दुर्गे शिवे भीमनादे सदा सर्वसिद्धि प्रदा कृष्णरूपे। विभूतो ब्रह्मा हरश्च नैव त्वमलं बलं च सा चण्डिकाखिल जगत् परिपालनाय नाजाय चाशुभभयस्य मतिं करोतु। या श्री स्वयं सुकृतीनां भवनेषु लक्ष्मी पापात्मनां कृतधियां हृदयेषु बुद्धि श्रद्धा सतां कुलजन प्रभवस्य लज्जा तां तां नतास्म परिपालय देवी विश्व। किं वर्णयाम तव रूपमचेन्द्रमेतत् किं चातिवीर्यमसुरक्षयतारि भूरि किं भावयेषु चरितानि तवाद्भुतानि सर्वेषु देव्यसुरदेवगणादिकेषु हेतुः समस्तजगतां त्रिगुणापि दोषैर्न ज्ञायसे हरिहरादिभिरप्यपारा सर्वाश्रया किलमिदं जगदं सबोध अव्याकृता हि परमा प्रकृति स्वमाद्यायस्या समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मुखेषु देवी। स्वाहा शिवैर्ग्रहणस्य तृप्तेतो रुच्चायसे त्वमत एव जनैः स्वदा च या मुक्तिहेतुरविचिन्त्य महाव्रता त्वमभ्यस्यसे मुद्गीतरम्यपदपाठवतां च साम्नां देवेत्रयी भगवते भवभावनाय वरदा च सर्वजगदां परमार्तिहन्त्री वेदासि देवी विदिता किल शास्त्रसारा दुर्गासि दुर्गभवसागरनौरसङ्गा श्रीकैटभारिहृदयैककृताधिवादा गौरी त्वमेव शशिमौलि सद्यः प्राणामोच महिषस्तरतीव चित्रं कैर्जीव्यते कुपितान्तकदर्शनेन देवी प्रसीद परमा भवति भवाय सद्यो विनाशयसि कोपवती कुलान् विज्ञातमेतदनुरैव यदा नीतं बलं सुविबलं महिषासुरस्य ते सम्मता जनपदे सुरनानि कुर्वन्तु नाम नरकाय चिराय पापं संग्राममृत्युमधिगम्य देवं प्रयान्तो मत्वेति नो न महितान् विनिहंसि देवी। रज्ज्वैव किं न भवति प्रकरोति भस्म सर्वासुरानर्यत्प्रहिषोणिशस्त्रं लोकान् प्रयान्तु रिपवोऽपि शस्त्रपूता इत्थं मतिर्भवति ते स्वपितेति साध्वी खड्गप्रभानिकरण स्फुरणैः सखोग्रैः शूलाग्रकान्तिनिवहेन दृशोऽसुराण यन्नागता विलयमञ्चुमदिन्दुखण्डो योग्याननं तव विलोकयतां तदेतत् दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैतदविचिन्त्यमतुल्यमन्ये वीर्यं जहन्त्रितदेव पराक्रमाणां वैरिष्वपि प्रकटितैव दया तवेत्थं केनोपमा भवतु तेस्य पराक्रमस्य रूपं जशत्रुभयकार्यतिहारिपुत्रि। आब हवन प्रारंभ भऽ रहल अछि। जिनका किनको विश्वास अछि ओ आदमी बैस सकै छै और जे हवन कुंड से दूर रहबै से एगो खाली रहते अहाँ का ध्यान करते हुए और सरस्वती माता के चरणों को प्रणाम करते हुए वहीं से प्रणाम करो सरस्वती माता को। माता सरस्वती आपके निमित्त जो पूजा किए कल से आज तक उनके निमित्त जो ये हवन हो रहा है इस हवन को आप स्वीकार करना। ओम धरती में हाथ लगाए यहीं पर हो गए। ओम पृथ्वी ते पात्रम द्योह अपि धानम ब्राह्मणस्य मुखे अमृते अमृतम जुहोमि। जल का छींटा लगा दो, फूल को डिप करो उस जल में और जल का छींटा वहाँ लगा दो जहाँ हाथ लगाए थे। ओम अग्निर्देवता वातो देवता सूर्यो देवता चंद्रमा देवता वसवो देवता रुद्रा देवता आदित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देव चंद्रो देवता वरुणो हस्ता स्वस्य त्रिधा बद्धो वृषभो रोर्भीति महो देवो मर्त्या विवेश। ओम अग्निमीले पुरोहितं यज्ञस्य यज्ञमुत्तमं भूतारं यज्ञधातमं। दोनों हाथ से प्रणाम करके वहाँ अर्पित कर दो जहाँ हाथ लगाए थे। जहाँ हाथ लगाए थे वो जगह यज्ञ कुंड है, ये यज्ञ की यज्ञशाला कहते हैं, इसको यज्ञ कहते हैं। अब ध्यान से कपूर उसमें डाले होंगे, पंडित जी को बोलो कपूर डाल करके और माचिस से प्रज्वलित करो उनको, कपूर के ऊपर माचिस लगा करके। ओम अग्निमीले पुरोहितं यज्ञस्य यज्ञमुत्तमं होतारं यज्ञधातमं। आप हाथ में रखे रहे पंडित जी को देते देवता विश्वे देवा देवता ओम अग्नि नमः। हाथ जोड़ लो। ओम चत्वारि शृंगा त्रयोस्य पादा द्वे शीर्षे सप्तहस्ता स्वस्य त्रिधा बद्धो वृषभोर्भीति महो देवो मर्त्या विवेश अग्नि नमः। अब 3 समिधा होगी। हवन की लकड़ी को समिधा कहते हैं, पंडित जी बताते जाएंगे एक एक करके। बीच में ऐसे देखो, मेरी ओर देखो एक बार, जैसे ये समिधा है कर लेना है, उसमें से एक लो। ओम, अभी केवल वही देंगे, अभी हम लोग नहीं देंगे। ओम ओम भू स्वाहा स्वाहा। छोड़ दो, दूसरा लो। ओम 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 भुवः स्वाहा स्वाहा। तीसरा ले लो। ओम ओम स्व स्वाहा। स्वाहा बेटा आपको हर एक बार बोलना है, मंत्र तो पंडित जी पढ़ते रहेंगे ये भी और दुर्गा सप्तशती का भी। आप हर एक बार स्वाहा के बाद, भागवत में ये लिखा हुआ है कि यज्ञ की पत्नी का नाम स्वाहा है, तो भगवान ने स्वाहा को ये आशीर्वाद दिया था कि जिन किसी भी देवी देवता के निमित्त हवन होगा वो स्वाहा से ही भगवती स्वीकार करेगी। इसलिए जिस बार स्वाहा नहीं कहोगे वो काउंट नहीं होगा, इसलिए हर एक बार स्वाहा करके डालना है। अब घी ले लो और चारों तरफ से थोड़ा सा घी डाल दो। ओम भूर्भुवः स्वः स्वाहा। चलिए अब आप सभी लोग शुरू कर दीजिए। ये वाली उंगली लीला बाबू का हवन नहीं छे, हमर सब हवन लीला बाबू से काज अर्जुन, हाँ अर्जुन, अर्जुन का छोटा यजमान हमारा यहाँ बैठा मम्मी के साथ। यहाँ मम्मी के पास बैठा है अर्जुन। अर्जुन को वही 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 आप बिठाओ बिठाओ बीच में बिठाओ। अर्जुन बैठ जाओ पापा और भैया के बीच में। स्वाहा स्वाहा सभी बोलिए। स्वाहा की आवाज और जय की आवाज कोने कोने तक होना चाहिए। ओम अम्बे अंबिके अंबालिके नमानयति दशना सुभद्रां कांतिलवासनं स्वाहा। जैसे कृष्ण पंडित जी जैसे बताएंगे चारों तरफ से बेटा देते जाना, जिससे प्रज्वलित हो जाए। कपूर बीच में देते रहिए। अब उसको छोड़ दो, घी वाले को छोड़ दो। अब पंडित जी बारी बारी से 9 समिधाएं होगी अलग अलग करके। ये नवग्रह की समिधा है। इसमें आक, पलाश, खैर, अपामार्ग, पीपर, गुलर, समी, दुर्बा और कुशा, ये 9 ग्रह के लिए अलग अलग है। कपूर देते रहियो, पहले समिधा बेसी नहीं दो दियो पहले। हे भगवान सतम पति मत्स्यास्वकच्छप नृसिंह वराहंस राजन्य विप्र विबुधे सुकृतावतारा त्वं पाहि नस्त्रिभुवनं च यथा धुनेशा भारं भुवो हरयदुत्तम बन्धनं ते नमस्तनन्ताय सहस्रमूर्तये सहस्रपादाक्षशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। सत्यव्रतं सत्यपरं सत्यं सत्यस्य योनिं निहितं च सत्ये सत्यस्य सत्यमृत सत्यनेत्रं सत्यात्मकं तं शरणं प्रपद्ये। आकाशात्पत्तं तोयं यथा गच्छति सागरं सर्वदेव नमस्कारः केशवं प्रतिगच्छति। एष निष्कण्टकः पन्थाः यत्र सम्पूज्यते हरिः कुपथं तं विजानीयात् गोविन्दरहितागमम्। सबके पास बाबू सामग्री और होते दो समिधा दे दो सबके पास दो सामग्री। कृष्णेन रसा वर्तमानो निवेशयन् मृतं च हिरण्ययेन सविता रथेन देवो याति भुवनानि पश्यन्। सूर्याय नमः स्वाहा। स्वाहा बोलिए सब लोग जोर से। स्वाहा नहीं बोलते हैं तो फिर प्रसाद कम मिलेगा। स्वाहा और जय जोर से बोलना है। कैसे? जैसे बोलिए सरस्वती माता की हाँ हाँ। ओम सूर्याय नमः स्वाहा। हाँ ऐसे दूसरा ले लो बेटा। ओम इमं देवा असबन्नगं सुबद्धं महते क्षत्राय महते ज्येष्ठाय महते जान इंद्र सिंद्रयाय मम मुस्य पुत्र मम पुत्रमते वृषभोमि राजा सोमोऽस्माकं ब्राह्मणानां राजा। ओम चंद्रमसे नमः स्वाहा। ओम अग्निर्मुधादिवः भगवत्पतेः पृथिव्यायम् अपाग्वं रेताग्वं सिन्वते। ओम भौमाय नमः स्वाहा। ओम उद्बुधस्वाग्ने प्रतिजाग्नि त्वामिष्टापूर्ते सर्वं श्रीथामयं च अस्मिन् सदस्ते अधिपरस्मिन् विश्वे देवा यजमानस्य सेदतो। बुद्धाय नमः स्वाहा। ओम बृहस्पते अत्यदरयो वरहादिमदिभातु क्रतुमज्जले जय जय छवसरित प्रजास्तदस्मासु द्रविणं देहि चित्रम्। ओम बृहस्पते नमः स्वाहा। ओम अन्नात् परिश्रुतो रसं ब्रह्मणा व्याजद्रं च सोमं प्रजापतेः ऋतेन सत्यम्रियं विपानावं शुक्रमन्ध्रसेन्द्रियसेदमृतं पयोमृतं मधु। शुक्राय नमः स्वाहा। ओम सन्नो देवीरभिष्टयामो भवन्तु वीतये संयोगभवन्तु नः। शनिश्चराय नमः स्वाहा। ओम कया नश्चित्रा भवतो ते सदा वृथा सखा कया सचिष्ठया वृता। राहवे नमः स्वाहा। ओम कृणवन्न केतवे पेशो मरया अपेशसे समसविधजाय केतवे नमः स्वाहा। अब बेटा घी से देते जाओगे स्वाहा में, और लास्ट वाला ड्रॉप जो है अभी थोड़ी देर जो कटोरी में पंडित जी जल रखे होंगे उसको टच कर देना है। पहले स्वाहा कह के उसमें डाल देना और लास्ट वाले से टच कर लेना। 4 बार महामृत्युंजय मंत्र से दो। ओम त्र्यंबकं यजामहे सुगन्धिं स्वाहा। ओम त्र्यंबकं यजामहे। पुष्टिवर्धनम् उर्वारुकमिव स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान्मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ ब्रह्मं यज्ञानं प्रथमं सुभूतो मे नावः ब्रह्मणे नमः स्वाहा। ॐ विष्णोः सनपत्रेस्थो विष्णोः शूरस् विष्णोर्ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा विष्णवे नमः स्वाहा। ॐ नमः संभवाय च वयोभवाय च नमः शङ्कराय च मस्कराय च नमः शिवाय च शिवधराय च नमः स्वाहा। ॐ सोना पृथिवीनो भवान् क्षरान्वेषणिः स्वाहा। ॐ आपो हिष्ठामयो भुवास्तानऊर्जे दधातना महे रणाय चक्षसे यो वः शिवतमो रसस्तस्य भाजयते हनः मातरः तस्मामरं मामोक्षयाय जन्मथापोजन यथा च नः स्वाहा। ॐ नमोऽस्तु सर्पेभ्यो ये के च पृथिवीमनोजेऽन्तरिक्षे देवेभ्यः स्वाहा। ॐ वास्तोस्पते प्रतिजानी स्मान् स्वावेशो अन्वीमो भवान् यद्वे मयि प्रतितन्नो दुःखस्वसनो भवदुपदेशं चतुष्पदे स्वाहा। ॐ शोणा पृथ्वीनोर्वाणक्षाणिवेशनिः स्वाहा। अब बेटा थोड़ा सा जल हाथ में ले लो, वहाँ अर्घा में जल है, अर्घा है जिसमें जल दिए थे, जल में लिया था। लेफ्ट से अर्घा को पकड़ो और राइट वाले हाथ में थोड़ा सा जल ले लो। पापा जी सारे बता रहे हैं वहाँ से ऐसे लेकर के चलिए और बोलो ओम ओम अनेन अनेन पूजनाख्येन धेनु कर्मणा क्षेन कर्मणा गणेश अंबिका नवग्रहाः प्रियताम नमः। नीचे छोड़ दो, नीचे छोड़ करके प्रणाम कर लो। अब ध्यान से ये देखो 56 बार। ओम नृत्य नमः स्वाहा। ओम वरुणाय नमः स्वाहा। ओम वायवे नमः स्वाहा। ओम अष्टवसुभ्यो नमः स्वाहा। ओम एकादश रुद्रेभ्यो नमः स्वाहा। की आवाज केवल आचार्य जी की ही आ रही है वहाँ पर, बाकी किसी की नहीं। नीलाकांत के सिवा किसी की आवाज नहीं आ रही है। स्वाहा हर एक लोग कहिए। ईशानाय नमः ओम इंद्राय नमः ओम अग्नये नमः ओम यमाय नमः ओम नृत्ये नमः ओम वरुणाय नमः ओम नंदीश्वराय नमः ओम शूल महाकालाभ्याम नमः ओम सब प्रजापतिभ्यो नमः ओम विष्णवे नमः ओम दुर्गायै नमः ओम सदा सहित पितृभ्यो नमः ओम मृत्युरोगाभ्याम नमः ओम अभ्यो नमः ओम मरुभ्यो नमः ओम पृथिव्यै नमः। कैसे सुनियो, वहाँ सुनियो बुआ, रुक जाओ। कैसे सुनियो विकास, वहाँ देखो क्या कर रहे हैं विकास जी। हाँ सामग्री वहाँ कम हो जाता है, उस पर ध्यान। सबको सामग्री दे दो, सामग्री बहुत है। चलो शुरू करो, शुरू करो। ओम पृथिव्यै नमः ओम गंगाय नदीभ्यो नमः ओम सब ओम वज्राय नमः ओम शक्तये नमः ओम दंडाय नमः ओम खड्गाय नमः ओम पाशाय नमः ओम अंकुशाय नमः ओम ऐन्द्रियै नमः ओम कौमार्यै नमः ओम ब्राह्मण्यै नमः ओम वाराह्यै नमः ओम चामुंडायै नमः ओम वैष्णव्यै नमः ओम माहेश्वर्यै नमः ओम वैनाट्यै नमः स्वाहा। बोलिए सरस्वती माता की। तो 8 बारी जो हवन होगा अभी वो सरस्वती माता के बीज मंत्र से होगा। सब सामान जैसे अभी 56 बार रखे थे वैसे अब 108 बार के लिए सभी अपने पास सामग्री रख लीजिए और भगवती माता के बीज मंत्र। बहुत सुंदर चलन के लिए वहाँ सामग्री ले लेना, किसी के पास बैठ करके और थोड़ा सा हवन कर लेना। सरस्वती माता के बीज मंत्र से हो। बीच में पलट सीधा ऐसे डालिए, चलिए। और स्वाहा वाला जो बचा हुआ है उसको साइड में भी रखते जाइए। जब प्रज्वत्यै नमः ओम ह्रीं सरस्वत्यै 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 नमः ओम आहुति दिया हुआ जिनके किसी के आगे में है सामग्री वो दे दीजिए पहले इसमें। जो स्वाहा वाला है वो दे दीजिए पंडित जी को, प्रज्वलित है स्वाहा वाला सामग्री। जानतोऽपि यथाज्ञस्य किमे तन्मुनिसत्तम। अयं च निकृत पुत्रे दानिर्भित्यतसोञ्जितः स्वाहा। स्वजनेन च संत्यक्तेषु हार्दिं तथाप्यति। एवमेष तथाहं च द्वाव्यप्यन्ततदुःखितो स्वाहा। दृष्टौ दोषे विषये भवत्वा कृष्टमानसौ। तत्किमेतन महाभाग यन्मोहो ज्ञानिनोरपि स्वाहा। ममास्य च भवत्येषा विवेकानन्दस्य मूढता स्वाहा। ऋषिरुवाच स्वाहा। ज्ञानमस्ति समस्तस्य जन्तुर्विषयगोचरे विषयश्च महाभाग यावि चैवं पृथक् पृथक्। दिवान्धा प्राणिनः केचिद्रात्रा वन्दासा पुरी स्वाहा। केचिद् दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः। ज्ञानिनो मनुजा सत्य किं नु ते नहि केवलं स्वाहा। यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः। ज्ञानं च तन्मनुष्याणां यत्तेषां भगवक्षिणां स्वाहा। मनुष्याणां च यत्तेषां तुल्यमन्यततो भयो। ज्ञाने विशति पश्येतान् पतङ्गाच्छावचञ्चुषु स्वाहा। कणमोक्षादृतान् मोहात् पीडमानान् अभिक्षुधा मानुषा मनुजव्याघ्रा साभिलाषा सुदानपति स्वाहा। लोभात् प्रत्युपकाराय नन्वेतां किं न पश्यसि तथापि मम दावर्ते मोहकर्ते निपातिता स्वाहा। महामाया प्रभावेण संसारस्थितिकारिणा तन्नात्र विस्मय कार्य योग निद्रा जगत्पतिः स्वाहा। महामाया हरश्चैषा तया सम्मोह्यते जगत्। ज्ञानिनामपि चेतांसि देवी भगवती सा स्वाहा। बालादाकृष्य मोहाय महामाया प्रयच्छति तथा विसृज्यते विश्वं जगदेतच्चराचरं स्वाहा। सैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तिर्हेतु भूता सनातनी स्वाहा। संसारबन्धुहेतुश्च सैव सर्वेश्वरेश्वरी स्वाहा। राज उवाच स्वाहा। भगवन् का हि सा देवी महामायेति या भवान् स्वाहा। ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च किं द्विज यत्प्रभावात् सा देवी यत्स्वरूपं यद्भवा स्वाहा। तत्सर्वं श्रोतुमिच्छामि त्वत्तो ब्रह्मविदाम्बर स्वाहा। ऋषिरुवाच स्वाहा। कमलोद्भूतो हन्तुं ब्रह्माणमद्यतो साभिकमले विष्णो ततो ब्रह्मा प्रजापते स्वाहा। दृष्ट्वा तावसुरोचो गुरु प्रसुप्तं जनार्दनं दृष्ट्वा वियोगनिद्रातामेकाग्रतः स्वाहा। विबोधनार्थाय हरिर्हरिकृतालयां विश्वेश्वरं जगद्धात्रीं स्तुतिसंहारकारिणीं स्वाहा। निद्रां भगवतीं विष्णोरतुलां तेजसः प्रभुः स्वाहा। राजोवाच स्वाहा। त्वं स्वाहा त्वं सदा त्वं हि वषट्कारः सदात्मिका स्वाहा। दात्मक्षरे नित्ये त्रिधा मातात्मिका सदा अर्धमात्रा सदा नित्या यानुच्चार्या विशेषतः स्वाहा। त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयि तार्यते विश्वं त्वयि तत्सृज्यते जगत् स्वाहा। त्वयि तत्पाल्यते कालरात्रि महारात्रि मोहरात्रि च दारुणा त्वं श्री त्वं श्रीश्वरी त्वं ह्रीं त्वं बुद्धोर्बोधलक्षणा स्वाहा। लज्जा पुष्टि तथा तुष्टि शान्तिर्शान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा स्वाहा। खड्गिनी चापिनी बाण भुषुण्डी परिघायुधा सौम्या सौम्यतरा शेषः सौम्य सौम्य सुन्दरी स्वाहा। परापराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् वस्तु सदस्वद्वाखिलात्मिके स्वाहा। तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयते तदा यदा त्वया जगत्सृष्ट्या जगत्पत्यादयो जगत् स्वाहा। सोऽपि निद्रावसंनीतः महेश्वर विष्णो शरीरग्रहणां महीशान एव च स्वाहा। कारितास्ते यतोस्त्वां कः स्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावैः सर्वधारयते संस्तुता स्वाहा। मोहेतो राधरसो वसुरो मधुकैटभो प्रबोधं च जगत्स्वामी नियतामच्युते लघु स्वाहा। बोधस्य कृतामस्य हन्तुमेतो महासुरौ स्वाहा। ऋषिरुवाच स्वाहा। एवं तदा तदा देवी तामसी तत्र वेदसा स्वाहा। विष्णो प्रबोधनार्थाय नियन्तं मधुकैटभो नेत्रस्य नासिका बाहुर्हृदयस्ततो रसः स्वाहा। निर्गम्य दर्शने तस्थो ब्रह्मण नेत्रत्रयोद्भासितां माला कुम्भकपालिनीरजकरां चन्द्रार्धजोडां परां सर्वार्कैश्वरभैरवाङ्कनिलयां परमावतीं चिन्तये। बोलिए पद्मावती मैया की जय। ओम चामुंडाय विचय नमः स्वाहा। स्वाहा में इसी आहुति लेकर के उनमें दो। ओम अंबायै नमः स्वाहा। ओम अंबिकायै नमः स्वाहा। ओम अंबालिकायै नमः स्वाहा। फूल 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 सामग्री और नहीं है ना, वहाँ ऊपर सामग्री नहीं है ना। अच्छा कोई नहीं, फूल लो हाथ में। ओम ध्यायेयं रत्नपीठे सुकल्पट्टं शृण्वतीं श्यामलाङ्गे नास्ते कां सरोजे शशकन्दरां वल्लकीं धारयन्तीं कलाबद्धमालां नियमितसच्चोलितां मातङ्गीं सङ्गपात्रां मधुरमधुमधुरां चित्रकोटां जगदम्बायै नमः। फूल रखो नीचे बेटा, रख करके प्रणाम करके घी ले लो। वस्त्रिकायै स्वाहा। पान का पत्ता ले लो। ओम बोलिए भवानी मैया की जय। ओम पान का पत्ता दीजिए। जय जय श्री मार्कंडेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये सकलावरणं त्रिनेत्रं वरदाम्बिके समनिशं वपुराश्रयामि। फूल रख करके भगवती को प्रणाम करके घी ले लो। स्वाहा। पान सुपारी ले। काली महारानी की, लक्ष्मी महारानी की और सरस्वती माता की। सबटा दुर्गा जी के भक्त सब सेहो पाछा में कुर्सी पर बैसल हवन करै छथिन, तें हुनको ध्यान कए कऽ अहाँ सब लिअ, फूल लिअ हाथ में। ओम तप्त हेम रुचिराम रविचंद्र गुरु जी के पास होगा, उसमें देखे तो वहाँ है। गुरु जी मौली है ना वहाँ, मौली हाँ बाबू हाथ में घी ले लिया। स्वाहा स्वाहा। जितनी बार आपकी होगी उसमें आहुति करना जरूरी है। ओम अम्बाई नमः स्वाहा। ओम अंबिकायै नमः स्वाहा। ओम अंबालिकायै नमः स्वाहा। फूल लीजिए। ओम बोलिए भुवनेश्वरी मैया की जय। घी की आहुति तो बेटा। स्वाहा। पान सुपारी ले लो उसके ऊपर। ओम जय जय श्री मार्कंडेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये विद्या स्तुतिर्नाम एकादशोत्सवः श्री जगदम्बार्पणमस्तु। ओम अम्बायै नमः स्वाहा। फूल को रख करके घी ले लो। स्वाहा। पान सुपारी लो। ओम जय जय श्री मार्कंडेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये फलस्तुतिर्नाम द्वादशोत्सवः श्री जगदम्बार्पणमस्तु। ओम अम्बायै नमः स्वाहा। ओम अंबिकायै नमः स्वाहा। ओम अंबालिकायै नमः स्वाहा। दुर्गा सप्तशती में प्रशांत चार चीज नहीं बोलते हैं, इति नहीं बोलते हैं, बध नहीं बोलते हैं और अध्याय नहीं बोलते हैं। मार्कंडेय जी इसका निवारण किए। इति शब्दों हर की जय। भगवती की रूप है ये। विद्यापति जी बहुत निश्चल भाव से भगवती को बोले, विदिता देवी विदिता हो अविरल केश सोहंती, एकानेक सहस को धारणी अरिडंगा पूर्णंती। कज्जल रूप तुअ काली कहिए, उज्जल रूप तुअ बानी, रविमंडल पर चंदा कहिए, गंगा कहिए पानी। ब्रह्मा घर ब्रह्मानी कहिए, हर घर कहिए गौरी। नारा ओम अम्बायै ओम अम्बायै नमः स्वाहा। ओम अंबिकायै नमः स्वाहा। ओम अंबालिकायै नमः स्वाहा। बोलिए सरस्वती माता की। खूब ध्यान से सरस्वती माता का ध्यान करके हाथ जोड़ लो बेटा। कृष्ण आप भी और सभी भक्त हाथ जोड़ लीजिए। सिद्ध कुंजिका स्तोत्रम शिवोवाच। ओम श्रुणुते प्रोक्षामि कुंजिका स्तोत्रमुक्ता। नमस्ते रुद्ररूपिण्ये नमस्ते मधुमर्दिनी नमः धारिण्ये नमस्ते महिषासुरी स्वाहा। नमस्ते शुभांगी च निशुंभासुरघातिनी जाग्रतमे महादेवी जपं सिद्धं कुरु मे स्वाहा। ऐंकारे विश्वरूपाय ह्रींकारे प्रतिपालिका क्लींकारे कामरूपिण्ये बीजरूपे नमोस्तुते स्वाहा। रामदा चंद्रघाती जयकारे वरदायिनी नित्यं नमस्ते मंत्ररूपिणी स्वाहा। ओम धाम धुरे पन्निं वां वें वां क्रां क्रीं क्रूं कालिका देवी शां क्षीं क्षुं मे शुभं कुरु स्वाहा। ओम हुं हुंकार रूपिण्ये जम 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 बनादिनीं भ्रां भ्रूं भ्रूं भैरवी भद्रे भवान्ये। ते नमो नमः स्वाहा। बिना पुस्तक धारणी की भगवती भारत देवी नमस्ते, भगवती भारत देवी नमस्ते, पुस्तक रंजन हस्ते, भगवती भारत देवी नमस्ते, पुस्तक रंजन हस्ते। सब आदमी आबि जाओ आगाँ, कनी कनी लऽ लिअ, गुलाम में हाथ लगा कऽ लगाउ, गुलाम के हाथ लग, सब गोटा के लगबाबो, गुलाम में हाथ लगबा कऽ कृष्ण के हाथ में दियौ। गोला हेतै बौआ लगबो, कृष्ण देतै गोला, गोला में सबके हाथ लगबा के आबि कऽ। नहीं नहीं गोला राखल, गोला कहाँ है? ओम भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्जत्राः स्थिरैरङ्गैस्तुष्टुवागुंसतनुभिर्दशे वहिते वहितं जदायुः शतमिन्नु शरदो अन्ति देवा जरानसक्राचरसन्तनूनां मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमित आजारमणिं कविगुं राजमतिं जनानामासन्ना पात्रं जनयन् देवाः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते स्वाहा। बोलिए यज्ञ पुरुष भगवान की। ध्यान रखिएगा, स्वाहा बाहर नहीं गिरे, बाहर नहीं, हवन कुंड में जाके या वहाँ बहुत सारे लोग खड़े हैं किन्हीं के हाथ में दीजिए। सब पूर्णाहुति हो गई तो अब एक बार सारा आने दीजिए, उसमें जब सारे आ जाएंगे तो चम्मच को उल्टा करके दुबे जी बाबू से बसोधारा दिलवा दीजिएगा। एक बार पहले सबको दिलवा दीजिए चारों तरफ से। बुआ आरती के तैयारी भेल या? हाँ आरती के तैयारी करू, तकर बाद जे छै से हिनका सबके अहाँ बड़ भक्त छियनि भगवान का। एक बार सब स्वाहा वाला दे दीजिए, नीचे नहीं गिरे, स्वाहा वाला सब दे दीजिए। बसोधारा का मंत्र बोले। हाँ हाँ बस तैयार है, सब डाल दिए ना बाबू। चम्मच को उल्टा करके घी को ऊपर से डालते जाओ और उठाते जाओ। हाइट तो तुम्हारी वैसे भी बहुत लंबी है, जितने ऊंचे उठेंगे उतना फल होगा। ओम बसोह पवित्रमसि सकलारं भजो पवित्रमसि सकलारं सविता पुनार्मसो पवित्रेण सकलारेण सुभागामधुक्षः। दोनों हाथ उठा करके माँ शारदे की सरस्वती माता के चरण को देखते रहिए और अपने मन में जो कामना है वो भगवती को अर्पित करके, और जितने जोर से जय लगाएंगे उतनी जल्दी कामना सफल होगी। बोलिए सरस्वती माता की, बिना पुस्तक धारणी की, बिना पुस्तक धारणी की। हाँ हाँ आने के बाद अभी ये पूर्णाहुति हो जाएगी, उसका हो गया है। उसके बाद जो है कृष्ण आ जाएगा, अपना जो सामान दिए थे दोनों लेके बेटा, लोटा और वो, अब आरती की तैयारी होगी। माँ शारदे का जल्दी से आरती बना। किस मंजुगान से तो जग को लुभा रही है, किस भाव में भवानी तो मग्न हो रही, बिनते यही हमारी क्यों न सुन रही है। हम पुत्र सब दुलारी, हमको दया मई तुमरे गोद में पढ़ाओ, अमृत जगत में हमको ज्ञान पिलाओ। मातेश्वरी तो सुन ले इतनी विनय हमारी, हर ले जगत से सब तुम बाधा विपत्ति जो सारी, दम्बिनी जय जय विद्यादा, कृपा करो शुभदायिनी माँ तुम समको ना। बोलिए सरस्वती माता की जय, बिना पुस्तक धारणी की जय। पुस्तक रंजित हस्ते भगवती भारती देवी नमस्ते वीणा पुस्तक रंजित हस्ते। खूब मन से देखियो गुलाल फूल में कऽ लऽ कऽ सिद्ध सरस्वती स्तोत्रम सा बच्चा भगवती के चरण में अर्पित किया। बसंत पंचमी का और उसका बाद सब फागुन का होली तक जे हमरा एहिठाम फंक्शन हेतै ताहिमे रंग और गुलाल चढ़ते, तैं सबसे पहले माता रानी के चरण से ई गुलाल चढ़े। बाबू दूटा फूल लऽ लिअ, फिर भगवान की पूजा में उठ के चले जाओ वहाँ बिल्कुल एकदम। पावकानः सरस्वती वाजेभिर्वाजिनीवती यज्ञं वस्तु धियावसु। ओम दोर्भिर्युक्ता चतुर्भिः मणिमणिवाक्षालां दधानां हस्ते निकं पद्मं सुतमति च शुक्रं पुस्तकं चापरेण या वै कुन्देन्दु स्फटिकमणिनिभां भास्माना समाना सा मे वाग्देव्यं निषद्वदने शारदा शुभ्रवर्णा अबीरं च गुलालं च शुभचन्दनमेव च भगवती श्रीरामे नमः। बड़े लोगों को चरणों में ही देते हैं लोग, अपने से छोटों को माथे। बहिना दीपितम च यत नीराजनम च देवेशी गृहताम जगदम्बिके एष कर्पूर दीपः सांग सवाहन सपरिवारायै भगवत्यै श्री सरस्वती नमः। आरती को उत्सर्ग करके भगवान जी को चढ़ा कर सदगुण वैभवशालिनी त्रिभुवन विख्याता मैया जय सरस्वती माता चंद्रवदन निर्मासिनी ज्योति मंगलकारी मैया ज्योति मंगलकारी मैया जय सरस्वती माता बाएं कर में वीणा दाएं कर माला मैया दाएं कर माला शेष मुकुट मणि सोहे शेष मुकुट मणि सोहे गल मोतियन माला मैया जय सरस्वती माता देवी शरण जो आए उनका उद्धार किया मैया उनका उद्धार किया बैठे मंदरा दासी बैठे मंदरा दासी रावण संहार किया मैया जय सरस्वती माता विद्या ज्ञान प्रदायिनी ज्ञान प्रकाश बरोहे मैया ज्ञान प्रकाश बरो मोह ज्ञान से मेरे का ज्ञान से मेरे का जग से ना। मांग सिंदूर विराजत टीको मृग मद को मैया टीको मृग मद को उगल से दो नयना निरमल से दो नयना चंद्र बदन को ओम जय अम्बे गौरी कनक समान कलेवर रातांबर राजे मैया रातांबर राजे रक्त भूषण माला लाल फूल गल माला कंठन बरसाजे ओम जय अम्बे गौरी हरिवाहन राजत खड़ग परधारे मैया खड़ग परधारे सुर नर मुनि जन सेवत सुर नर मुनि जन सेवत तिनगे लोधारी ओम जय अम्बे गौरी कानन कुंडल शोभित नासाग्रे मोती मैया नासाग्रे मोती कोटि गजंद्र दिवाकर कोटि कोटि शूल प्रभाकर राजत समज्योति ओम जय अम्बे गौरी सोमनि सोम विडारे महिषासुर धारे मैया महिषासुर धारे धूम्र विलोचन नयना मधुर विलोचन नयना निसदिन मदमाति ओम जय अम्बे गौरी चंड मुंड संहारे सोनित बीज हरे मैया सोनित बीज हरे मधु कैटभ तो मारे मधु कैटभ तो मारे सुर भयहीन करे ओम जय अम्बे गौरी ब्रह्माणि रुद्राणि तुम कमला रानी मैया तुम कमला रानी आगम निगम बखानी वेद पुराण बखानी तुम शिव पटरानी ओम जय अम्बे गौरी 64 योगिनी गावत नृत्य करत भैरो मैया नृत्य करत भैरो बाजत ताल मृदंगा बज बज ढोल मृदंगा अरु बाजत डमरू। भुजेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। आर्तिक्यं समर्पयामि सर्वेभ्यो देवी देवताभ्यो नमः। वाग्देवतायै नमः। आरती के प्रणाम कर लियो बुआ आ सबके देखा दियो, सबके फूल दियो ना हाथ में। आरती के प्रणाम करा के बुआ का सबके देखा दियो, उनके दियो बस हो गेल बेटा। तो हाँ प्रणाम कर। चन जाने विलपनं परं जाने माता स्वदनु शरणं कृष्णहरणं विधेया ज्ञानेन प्रवीण विरहेण रसतया विधेया विश्वतो सम्भाव्यां तमक्षं परत्रैर्यावाभूमि देव एकः। हरि ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। हरि एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्। हरि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। हरि महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। हरि कात्यायन पुष्पांजलिं समर्पयामि भगवत्यै श्री सरस्वत्यै नमः। बोलिए सरस्वती माता की जय हो। आप जल के छींटा लगा दियो, सब गोटा जल के छींटा लऽ कऽ अपना अपना जगह पर चल जाओ। आगा में कनेक मिथिला एकता विकास परिषदक सब गोटा के आबऽ दियौन। ई बौआ जे छै से निमंत्रण देथिन भगवती के, ओहि काल में सब गोटा के रहबाक चाही। ओम जौ शांतिरंतरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्पृथिवी देवाः शान्तिर्ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। ओम आपो हिष्ठामयो। भुवस्तानो वृजे दधातनः महेरणाय चक्षसे यो भासिमतमो तस्य भाजयते हनः स्तेरिव मातरः तस्मामरन्मां बोधक्षाय जन्मत् आपो जनयथा च नः। जय भगवती। आओ आओ आगा आबै जाय जाओ। धर्म की जय हो, अधर्म का नाश हो, प्राणियों में सद्भावना हो, विश्व का कल्याण हो, गौ माता की जय हो, सनातन धर्म की जय हो, भारत माता की जय हो, गौ माता की जय हो, अपने माता पिता की जय हो, गुरु महाराज की जय हो, गंगा महारानी की जय हो। हर हर महादेव। जय श्री राधे। माई मेरी सखिया जोता वाले माता तेरी सदा ही जय। जय श्री राम, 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 जय श्री राम। अहाँके पूजा कऽ सकै छथि तऽ हम अज्ञानी आदमी केना पूजा करब अहाँके? बौआ एकटा निर्माल्य वाला फूल उठा लिअ हाथसँ, ओहिठामसँ कौलका वाला फूल, हाँ पैर लगा, एकटा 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 फूल उठा लिअ। आइ पूजामे जे केओ विघ्न बाधा देथिन ताहि वास्ते होइ छै ई। खूब सुन्दरसँ एहि कोनमे के फेकबै नॉर्थ ईस्टमे, जहन कहब मन्त्र पढ़ि कऽ तखन कहियौ ओम ते सर्वे विलयम यान्तु ये माम हिंसति हिंसका। अहूँ सब कार्यकर्तो पढ़ू ई। मृत्यु रोग भय क्लेशाः पतन्तु रिपुमस्तके। खूब जोर से कोनमे के फेक दियौ। कहै छथिन जतेक बाद में आधा करे वाला यश वही कोनमे चल जाए। आ फेर कल जोड़ लिअ भगवती का, फेर चरण छू। आब अहाँके हाथ सब गोटा देह पकड़ने रहता है, बच्चा का हाथ सब गोटा एक दोसर से चैन बना लिअ पूरा। कहियौ ओम बौआ, हाँ आपको पढ़ना है और इन लोगों की ओर देखना है। जब निमंत्रण देने लगे तो सब के साथ सब लोगों के पास ओम ते सर्वे विलयम यान्तु उत्तिष्ठ त्वम महामाये शुभाम पूजाम प्रगृह्य मे कुरुष्व मम कल्याणम अष्टाभिः शक्तिभिः सह गच्छ गच्छ परम स्थानम स्वस्थानम देवी शारदे यत्पूजितं मया देवी परिपूर्णम तदस्तु मे। ओम बागीश्वरी जगन्माता स्वस्थानम गच्छ पूजिते। अब हिनका सब गोटा के दिसन तकियौ ना। मुन्ना जी हमर बहुत सुंदर बात कहै छथिन। कतऽ छथिन मुन्ना जी? जे सर सब गोटा के यदि मोन रहतै अनुकूल भेल तऽ भगवती के बच्चा निमंत्रण दै छनि अगिला वर्षक लेल। सरस्वती माता का आ लक्ष्मी माता का गणेश जी के विसर्जन नहीं होइ छनि। हिनका कहै छथिन मई रमस्व अहाँ हमरा संगे रहू। तऽ ई बच्चा पुरका साल पूजा करे के लेल भगवती के निमंत्रण दै छनि। तऽ एहि बच्चा के अहाँ सब गोटा के स्वस्ति कहबाक यऽ जे ई बच्चा निमंत्रण दै छथिन। कहियौ बेटा ओम यत्पूजितं मया देवी परिपूर्णम तदस्तु मे। संवत्सरे व्यतीते तो पुनरा गमनाय वै इमाम पूजाम मया देवी यथाशक्ति निवेदिताम रक्षणात् समादाय ब्रजम स्वस्थान मुत्तमम। ओम सांग सवाहन सपरिवार भगवती श्री सरस्वती पूजतास प्रसिद्ध क्षमस्व मयि रमस्व। माथा में लगा बोले सरस्वती माता की। अब अहाँ सब बैस जाओ 2 मिनट बच्चा सब प्रार्थना करवा कऽ सब पंडित जी सबके दक्षिणा दिलवा कऽ आ तकर बाद जे छै से सब गोटा के प्रसाद दै छी। खूब मोन से खूब सुंदर। तावत काल तक जाय कहियो जतेक जोर से जे जाय कहबै तोरा तते प्रसाद दे। सरस्वती माता की, बिना पुस्तक धारणी की। जग में बड़ा है तेरा नाम माता सरस्वती तुम्हें प्रणाम। मैहर में है तेरा धाम बनाती। काटी सबके बिगड़े काम। वीणा पुस्तक धारिणी माता, महिमा तेरी जगत विख्याता। सर्वप्रथम तुम्हें ब्रह्मा बनाए, स्वर सुधा जग में बरसाए। माता मेरे स्वर में आओ, मैं मूरख विद्वान बनाओ। चरण शरण में तेरे आया, दर पे आके शीश झुकाया। जय हो वीणा पुस्तक धारिणी, ज्ञान दायिनी हंस वाहिनी। जय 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 वीणा कर धारी, करती सदा तो हंस सवारी। जग में ज्ञान की ज्योत फैलाती, धरा के सारे पाप मिटाती। तेरी कृपा दृष्टि से माता, भय वाल्मीकि जग विख्याता। माँ तुमसे ही पाकर ज्ञान, तुलसी सुर हुए विद्यावान। आके तेरे चरणों के पास, ज्ञान पा गए कालिदास। विनय करूं बहु भांति तेरी, रखो लाज जननी अब मेरी। दुर्गम काज धरा पर कीन्हा, शारदा नाम सकल जग लीन्हा। नाम जपे मंगल सब होई, संशय इसमें करे न कोई। नाम शारदे जग विख्याता, दूर करे सब संकट माता। बल बुद्धि विद्या देने वाली, जय हो माता मैहर वाली। आल्हा तेरे दर पे आया, अपना शीश वो तुझे चढ़ाया। आल्हा पे माँ कृपा बरसाई, आल्हा को मैया अमर बनाई। ब्रह्मा विष्णु महेश भी आते, तेरे दर पे शीश झुकाते। वंदन करूं सरस्वती, चरण कमल सिर नाय। दूर करो अज्ञान मेरे, मोहि पर हो सहाय। वीणा से तूने स्वर को बनाया, शब्दों में श्रृंगार सजाया। सातों सुर जब स्वर में आते, जग को मंत्र मुग्ध कर जाते। श्वेत वस्त्र तेरे तन पे सोहे, तेरी छवि तीनों लोक को मोहे। रूप चतुर्भुज धारी माता, तीनों लोक तेरा गुण गाता। श्वेत कमल पे आसन लाए, श्वेत रंग तेरे मन भाए। वसंत पंचमी को तू आई, ऋतु वसंत को संग मिलाई। जन्मोत्सव मैं तेरा मनाऊं, श्रद्धा पूर्वक भोग लगाऊं। माता मेरे घर में आओ, मुझको भी तुम सफल बनाओ। मांगू मैं तुमसे वरदान, माँ मुझको भी दे दो ज्ञान। जय चंद्र बदनी माँ पद्माशिनी, शारद सद्गुण वैभवशालिनी। बाएं बीड़ा दाएं कर माला, कर में सोहे श्वेत वरमाला। शीश मुकुट मस्तक पे सोहे, सुर नर मुनि सब का मन मोहे। कान में बाली पाँव पैजनिया, गले हार सोहे नाक नथुनिया। सरस्वती भद्रा महामाया, तेरा कोई पार न पाया। माँ तुमसे पाकर वरदान, आल्हा बन गया भक्त महान। निश दिन तेरे शरण में आता, आज भी तुमको फूल चढ़ाता। मैहर में तेरा दरबार, करके बैठी हो श्रृंगार। जो देखे देखत रह जाए, धन्य होते तेरे दर्शन पाए। जो भी आते तेरे धाम, बनते उसके सारे काम। माँ मेरे सर पे रख दो हाथ, सदा रहो तुम मेरे साथ। वीणा पुस्तक धारिणी, जग का करे कल्याण। निज भक्तों को देती माँ, बल बुद्धि विद्या ज्ञान।